आउँ सधैँ झैँ हामी 5 वटा श्लोकहरूलाई अध्ययन गरौँ, स्वाध्याय गरौँ। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्प्रियः। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्प्रियः। वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। यः सर्वत्राणविस्नेहस्तत्तत्प्राप्य शुभाशुभम्। नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यः सर्वत्राणविस्नेहस्तत्तत्प्राप्य शुभाशुभम्। नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कुर्मोऽङ्गानिव सर्वशः। यदा संहरते चायं कुर्मोऽङ्गानिव सर्वशः। इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः। विषया विनिवर्तन्ते निराहारस्य देहिनः। रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो यपि कौन्तेय पुरुषस्य विपश्चितः। यततो यपि कौन्तेय पुरुषस्य विपश्चितः। इन्द्रियाणि प्रमाथीनि हरन्ति प्रसवं मनः। यततो यपि कौन्तेय पुरुषस्य विपश्चितः। इन्द्रियाणि प्रमाथीनि हरन्ति प्रसवं मनः। जय श्री कृष्ण, जय श्री राधे।